प्रसीदामि। भगवति भयोच्छेदे कात्यायनि च कामदे कालकृतिकौशिकि त्वं कात्यायनि नमोऽस्तुते। रुद्रचण्डे प्रचण्डासि प्रचण्डगणनाशिनि रक्ष मां सर्वतो देवि विश्वेश्वरि नमोऽस्तुते। दुर्गोत्तारिणि दुर्गे त्वं सर्वाशुभविनाशिनि धर्मार्थकाममोक्षाय नित्यं मे वरदा भव। प्रचण्डे चण्डमुण्डारे मुण्डमाला विभूषिते नमस्तुभ्यं निशुम्भाय शुम्भभीषणकारिणि। ॐ दुर्गे दुर्गे।